श्रीमद्भागवते महापुराणे दशमस्कन्धे अथ अष्टादशोऽध्यायः। श्रीशुक उवाच अतः कृष्णः परिवृतः ज्ञातिभिर्मुदितात्मभिः अनुगीयमानोऽन्यविशद् व्रजं गोकुलमण्डितं। व्रजे विक्रीडतोरेवं गोपालच्छद्ममायया ग्रीष्मो नामर्तुरभवत् नातिप्रेयान् शरीरिणां। स च वृन्दावनगुणैः वसन्त इव लक्षितः यत्रास्ते भगवान् साक्षात् रामेण सह केशवः। यत्र निर्जरनिर्ह्राद निवृत्तस्वनजिल्लिकं शश्वत्तच्छिखरर्जीष द्रुममण्डलमण्डितं। सरित्सरः प्रस्रवणोर्मिवायुना कल्हारकञ्चोत्पलरेणुहारिणा न विद्यते यत्र वनौकसान्दवो निदाकवह्न्यर्कभवोतिशाद्वले। अगाधतो यः ह्रदिनीतटोर्मिभिः द्रवत्पुरीष्याः पुलिनैः समन्ततः न यत्र चण्डांशुकराविशोल्बना भुवोरसं शाद्वलितं च गृह्णते। वनं कुसुमितं श्रीमन् न तच्चित्रमृगद्विजं गायन्मयूरभ्रमरं कूजत्कोकिलसारसं। क्रीडिष्यमानस्तत्कृष्णो भगवान् बलसंयुत वेणुं विरणयन् गोपैः गोदनैः संवृतो विशत्। प्रवालबर्हस्तबक स्रग्धातु कृतभूषणाः रामकृष्णादयो गोपा न नृतुर्युयुधुर्जगुः। कृष्णस्य नृत्यतः केचिज्जगुः केचित् अवादयन् वेणुपाणितलैः शृङ्गैः प्रशशंसुरतापरे। गोपजातिप्रतिच्छन्नौ देवा गोपालरूपिणः ईडिरे कृष्णरामौ च नटा इव नटं नृप। ब्राह्मणैर्लङ्कनैक्षेपैः आस्फोटनविकर्षणैः चिक्रीडदुर्नियुद्धेन काकपक्षधरौ क्वचित्। क्वचिन्नृत्यत्सु चान्येषु गायकौ वादकौ स्वयं शशंस्तुर्महाराज साधु साध्विति वादिनौ। क्वचित् बिल्वै क्वचित् कुम्भैः क्वचामलकमुष्टिभिः अस्पृश्य नेत्रबन्धाद्यैः क्वचिन्मृगकगेहया क्वचिच्च दर्दुरप्लावैः विविधैरुपहासकैः कदाचित् स्पन्दोलिकया कर्हिचिन्नृपचेष्टया। एवं तौ लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वने नद्यद्रिद्रोणिकुञ्जेषु काननेषु सरस्सु च। पशून् चारयतो गोपैः तद्वने रामकृष्णयोः गोपरूपी प्रलम्बोगात् असुरस्तज्जिहीर्षया। तं विद्वानपि दाशार्हः भगवान् सर्वदर्शनः अन्वमोदत तत्सख्यं वदं तस्य विचिन्तयन्। तत्रोपाहूय गोपालान् कृष्णः प्राह विहारवित् हे गोपा विहरिष्यामः द्वन्द्वीभूय यतायतम्। तत्र चक्रुः परिवृडौ गोपा रामजनार्दनौ कृष्णसङ्गट्टिनः केचिद् आसन् रामस्य चापरे। आचेरुर्विविधा क्रीडा बाह्यवाहकलक्षणाः यत्र आरोहन्ति जेतारः वहन्ति च पराजिताः। वहन्तो बाह्यमानाश्च चारयन्तश्च गोदनं बाण्डीरकं नाम वटं जग्मुः कृष्णपुरोगमाः। रामः सङ्गट्टिनो यर्हि श्रीदाम वृषभादयः क्रीडायां जयिनस्तांस्तान् ऊहु कृष्णादयो नृप। उवाह कृष्णो भगवान् श्रीदामानं पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणीसुतम्। अविषह्यं मन्यमानः कृष्णं दानवपुङ्गवः वहन् धृततरं प्रागात् अवरोहणतः परम्। तमुद्वहन् धरणिधरेन्द्रगौरवं महासुरो विगतरयो निजं वपुः। स आस्थितः पुरटपरिच्छदो बभौ तडिद्युमान् उडुपदिवाट् इवाम्बुदः। निरीक्ष्य तद्वपुरलमम्बरे चरत् प्रदीप्तदृग्भ्रुकुटीतटोग्रदंष्ट्रकं ज्वलच्छिकं कटककिरीटकुण्डल द्विषाद्बुदं हलधर ईषदत्रसत्। अतागतस्मृतिरभयोरिपुं बलो विहाय सात्तमिव हरन्तमात्मनः। रुषाहणच्चिरसि दृढेन मुष्टिना सुरादिपो गिरिमिव वज्ररंहसा।
स आहतः सपदि विशीर्णमस्तको मुखाद्वमन्रुदिरम् अपस्मृते सुरः महारवं व्यसुरपतत्समीरयन् गिरिर्यतामगवत आयुधाहतः दृष्ट्वा प्रलम्बं निहतं बलेन बलशालिना गोपासु विस्मिता आसन् साधु साध्वितिवादिनः आशिषोऽभिगृह्णन्तस्तं प्रशशंसुस्तदर्हणम् प्रत्येगातमिवालिङ्ग्य प्रेमविह्वलचेतसः पापे प्रलम्बे निहते देवाः परमनिर्वृताः अभ्यवर्षन् बलं माल्यैः शशंसुर्साधु साध्विति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रलम्बवधो नाम 18 अध्यायः।